सौख्यप्रदम्। ॐ श्री परमात्मने नमः। अथ श्री विष्णुसहस्रनामस्तोत्रम्। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमोच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायनोवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषतः। युधिष्ठिरोवाच किमेकं दैवतं लोके किमवाप्येकं परायणं तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवा शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपनमुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्मोवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं तुवन्नामः सहस्रेण पुरुषः सततोत्थितः तमेवाचार्चयन्नित्यं भक्त्या पुरुषमव्ययम् ध्यायन्स्तुवन्नमस्यश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं तुवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं तवैरर्चिन्नर सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यः परायणम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो व्ययः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यन्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्य भवत् प्रभु भूतकृत् भूतभृत् भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। योगो योगविदां नेता प्रधान पुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः। स्वयंभू शम्भुरादित्यः पुष्कराक्षो महासनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभु विश्वकर्मा मनोस्तोष्टास्थविष्टास्थविरो ध्रुव आग्राह्य शाश्वतः कृष्णो लोहिताक्ष प्रतर्दनः प्रभुतस्त्रीककुबधाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठश्रेष्ठः प्रजापति हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्ष कृतज्ञ कृतिरात्मवान् सुरेशा शरणं शर्म विश्वरेता प्रजाभवः अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धि सर्वादिरच्युतः वृषा कपिरमे आत्मा सर्वयोगविनिश्रितः
वसुर्वा सुमना सत्य समात्मा संवितः समः अमोघा पुण्डरीकाक्षो वृषकर्मा वृषाकृति रुद्रो बहुशिरा बभ्रुर्विश्वयोनि शुचिस्रवः अमृतः शाश्वतः स्थाणुर्बरारोहो महातपः सर्वगः सर्वविधिभानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदं व्यङ्गो वेदाङ्गो वेदवित् कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्व्यूहा चतुर्द्रंष्टचतुर्भुजः प्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः शुचिरुर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधु अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान्नमे आत्मा महादृदृक् महेश्वासो महीभरिता श्रीनिवास सतां गतिः अनिरुद्धासुरानन्दो गोविन्दो गोविदाम्पति मरीचिर्दमनो हंसा सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपा पद्मनाभः प्रजापति अमृत्यु सर्वदृक्सिंह सन्दाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यसत्य पराक्रमः निमिषो अनिमिषास्रग्वी वाचस्पतिरुदारधि अग्रणिर्ग्रामणि श्रीमान्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दन अह संवर्तको वनिहिरनीलो धरणीधर सुप्रसाद प्रसन्नात्मा विश्वभुग्विभु सत्कर्ता सत्कृतः साधुर्जन्युर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टशिष्टकृत्सुचि सिद्धार्थ सिद्धसंकल्प सिद्धिदा सिद्धिसाधना वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः वरधनो वर्धमानः विविक्तश्रुतिसागरः सुहुजो दुर्धरो वाग्मी महेन्द्रो वसुधो वसुः नैकरूपो बृहद्रूपसिपिविष्टः प्रकाशनः ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापना हृदस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतां सुद्भवो भानुः ससबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवनः पावनो नलः कामः कामकृतकान्तः कामकामप्रदा प्रभु युगादिकृद्युगाभरतो नैकमायो महासनः अदृश्यो व्यक्तरूपः सहस्रजितनन्तजिते इष्टो विशिष्टशिष्टेष्टः शिखण्डे नहुसो वृषः क्रोधः क्रोधकृतिकर्ता विश्वबाहुर्महीधर अच्युता प्रथिता प्राणदो वासवानुजः अपां निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः कन्दकन्दधरो धुर्यो वरदो वायुवाहन वासुदेवो बृहद्भानुः रादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरशौरिर्जनेश्वरः अनुकूलशतावर्तः पद्मनिवेक्षणः पद्मनाभो रविन्दाक्ष पद्मगर्भः शरीरभृते महर्धिरिद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः
सर्वलक्षणलक्षणीयो लक्ष्मीवान् शमितिञ्जयः वीक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवानः मितासनः उद्भवक्षोभणो देव श्रीगर्भः परमेश्वरः कारणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थान संस्थान स्थानदो ध्रुवः पररधि परमस्पष्ट तुष्टपुष्ट सुवेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुषः प्राणदः प्रणवः पृथुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणु प्रमाणं बीजमाप्ययम् अर्थो महाकोशो महाभोगो महाधन अनिर्विण्ण सदामरसि लोकाधिष्ठानमद्भुतः सनातनः तमः कबीराप्ययः अर्थो महाकोशो महाभोगो महाधनः विस्तारस्थावरस्थाणु प्रमाणं बीजमव्ययम् अर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णथविष्टो भूर्धर्मो युपमहामकः नक्षत्रनेमिर्नक्षत्री क्षमक्षमा समीहनः यज्ञयुज्यो महेजश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदा सुहृदे मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः सुवसो व्यापी नैकात्मा नैककर्मकृते वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृत् धर्मी सदसक्षरमक्षरम् अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गवास्तिनेमि सत्त्वस्था सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृतिगुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातन शरीराभूतभृतभोक्ता कपीन्द्रो भूरि दक्षिणः सोमपोमृतपः सोमा पुरुजित पुरुषोत्तमः विनयो जय सत्यसन्धो दासार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः आम्भो निधिरनन्तात्मा महोदधिसयुन्तकः अजो महार स्वाभाव्यो जितामित्रप्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदिनीपति त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गकृतान्तकृते महावराहो गोविन्द सुसेन कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरा वेदासाङ्गजितः कृष्णो दृढः शङ्करशणोच्युतः वरुणो वृक्षा पुष्कराक्षो महामनः भगवान् भगः नन्दी वनमाली हलायुधा आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशुरे दारुणो द्रविणप्रदः दिवि सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिशामा सामगः साम निर्वाणं भेषजं विषगे संन्यासा कृच्छमा शान्तो निष्ठा शान्तिपरायणम् शुभांगा शान्तिदः स्रष्टा कुमुदा कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृत्तात्मा संक्षेप्ता क्षेमकृत् शिवः श्रीवत्सवक्षा श्रीवासा श्रीपति श्रीमताम्बरः श्रीद श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः
श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गसतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयः उदीर्ण सर्वतः चक्षुरनीशा शाश्वतः स्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिस्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमिनिः वीरः शौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरि कामदेवः कामपालः कामिकान्तः कृतागमः अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद् ब्रह्मा ब्रह्म ब्रह्मा विवर्धन ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रिया महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः ताभ्यस्तव प्रियस्तोत्रं स्तुतितो तारणप्रियः पूर्णपूरयिता पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गतिः सत्कृति सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवाससुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्ता शतमूर्ति शताननः एको नैकः सवः कः किं यत्तत् पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गचन्दनाङ्गदिः वीरः विषमः शून्यो धृता शिरचलः चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकदृगे सुमेधा मेधजो धन्य सत्यमेधाधराधरः तेजो वृषोदुतिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गति चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपाते समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धन इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः महारथो महागर्तो महाभूतो महानिधि कुमुदा कुन्दरः कुन्दा परजन्य पावनो नीलः अमृतां सुमृतवपुः सर्वज्ञ सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजित् शत्रुतापना न्यग्रोधोदुम्बरः स्वत्थः सानुरान्ध्रनिषूदनः सहर्षासि सप्तजिह्वा सप्तैधा सप्तवाहना अमूर्तिरनघो चिन्त्यो भयकृद् भयनाशना अणुर्बृहत् कृशस्थूलो गुणभिन्निर्गुणो महान् अधृता स्वधृता स्वस्य प्राग्वंशो वंशवर्धना भारभृति कथितो योगी योगी स सर्वकामदः आश्रमश्रमणक्षामा सुपर्णो वायुवाहना धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजित सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः
अभिप्राय प्रियार्होः प्रियकृत प्रीतिवर्धनः विहाय सगतिरे ज्योतिरे सुरुचिर्हुत भुग विभु रविर्विरोचनः सूर्य सविता रविलोचनः अनन्तो हुत भुग्भोक्ता सुखदो नैकजोग्रजः अनिर्विण्ण सदा मर्षि लोकाधिष्ठानमद्भुतः सनातन सनातनः तमः कपिल कपिराप्ययः स्वस्तिदा स्वस्तिग्रे स्वस्ति स्वस्ति भोग स्वस्ति दक्षिणा अरौद्रा कुण्डली चक्रे विक्रमे रुचित शासन सप्ताधिक शब्दसः शिशिर सर्वरीकरा आक्रूरपेशलो दक्षो दक्षिण क्षमिराम्बर विद्वत्तमो वीतभय पुण्य श्रवण कीर्तन उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशन वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापः चतुरस्रो गभीरात्मा विदिशो व्याधिशो दिशा अनादिर्भुर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रम आधार निलयो धाता पुष्पः सप्रजागरः ऊर्ध्वगः सत्पथाचार प्राणदः प्रणवपण प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवन तत्त्वं तत्त्वविधेकात्मा जन्म मृत्युजरातिगः भूर्भुवस्वस्तरुस्तार सविता प्रपितामह यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद् यज्ञकृद् यज्ञी यज्ञभोग यज्ञसाधन यज्ञान्तकृद् यज्ञगुह्य मन्नमन्नादयेव च आत्मयोनि स्वयं जातो वैखान सामगायनः देवकी नन्दनः स्रष्टा क्षितीश पापनाशनः शङ्खभृन्नन्दकी चक्री सार्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नमैति इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितं यैदं शृणुयात् नित्यं यस्यापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमोत्रेय च मानव वेदान्तगो ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्योधन समृद्धस्य शूद्रसुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् कामानुवाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजां भक्तिमान्य सदोत्थाय शुचिस्तदगतमानस सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ख्याति प्राधान्यमेव च अचलं श्रियमाप्नोति श्रेय प्राप्नोत्यनुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो धुतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धमुच्येत बन्धनात् भयान्मुच्येत भीतस्तो मुच्येतापन्न आपदः दुर्गाण्यतितरत्यासु पुरुषः पुरुषोत्तमं तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनं न वासुदेवभक्तानामाशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं नैवोपजायते इमं स्तवमदीयान श्रद्धा भक्ति समन्विता युज्येतात्मसुखं शान्ति स्त्रीधृति स्मृतिकृतिभिः न क्रोधो न च मात्सर्यं न लोभो न शुभामति भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौषचन्द्रार्कनक्षत्राकं दिशो भुर्महोदधि वासुदेवस्य वीर्येण वित्रितानि महात्मना ससुरासुरगन्धर्वं सयक्षोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धि सत्त्वं तेजोबलं धृति वासुदेवात्मकन्याहो क्षेत्रं क्षेत्रज्ञ एव च सर्वागमनमाचार प्रथमं परिकल्पते आचार प्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषय पितरो देवा महाभूतानि दातव जङ्गमा जङ्गमं छेदं जगन्नारायणोद्भवं योगो ज्ञानं तथा साङ्ख्यं विद्याशिल्पादिकर्म च वेदः शास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रिलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगाव्यया इमं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितं पठेद्यैक्षेत् पुरुषः श्रेयप्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रवाप्ययं
भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम्। ओम तत्सति श्रीमहाभारते शतशास्त्रायां संहितायां वैयासिक्यमानुशासनिके पर्वणि भीष्मयुधिष्ठिरसंवादे श्रीविष्णुर्दिव्यसहस्रनामस्तोत्रं। हरि ओम तत्सत्, हरि ओम तत्सत्, हरि ओम तत्सत्। हरे कृष्ण। हजुरहरू सबैजना मेरो दिव्य लाइभमा गार्गी चौलागाई युट्युब च्यानलमा जोडिरहनु भएको छ। सब्सक्राइब गरिदिनु होला, एक लाइक गरिदिनु होला, कमेन्ट गरिदिनु होला, सेयर गरिदिनु होला। अब 1 अध्याय गीता पाठ सुनौँ। 13 अध्याय गीता पाठ। घरमा हुनुहुन्छ भने पुस्तक हेर्नु होला, यो सजिलो छ। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता त्रयोदशो अध्याय। श्री भगवान् उवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो व्यक्तितं प्राहुः क्षेत्रज्ञम् इति तद्विदः। क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानं मतं मम। तत्क्षेत्रं यच्चादृक्ष यद्विकारि यतश्च यत्सत् यो यत्प्रभावश्च तत्समासेन मे शृणु। ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमधुरविनिश्चितैः। महाभूतानि अहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकं च पञ्चचेन्द्रियगोचरा। इच्छादेश सुखं दुःखं सङ्घातश्चेतना धृतिः एतत्क्षेत्रं समासेन सविकारमुदाहृतम्। अमानितमदम्भित्तम् अहिंसा शान्तिरार्जवम् आचार्योपासनं शौचं धैर्यम् आत्मविनिग्रहः। इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम्। आसक्तिरनभिसङ्गपुत्रधारगृहादिषु नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु। मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवितं रतिर्जन संसदि। अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम्। अज्ञानं यदतोऽन्यथा ज्ञेयं यत् प्रवक्ष्यामि यस्गतामृतमश्नुते अनादिमत्परं ब्रह्म न सदुच्यते। सर्वतः पाणिपादं तत्सर्वो शिशिरोमुखं सर्वतः श्रुतिमन् लोके सर्वमावृत्य तिष्ठति। सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् अशक्तं सर्वभृच्चैव निर्गुणं गुणभोक्तृ च। बहिरन्तश्च भूतानामचरं चरमेव च सूक्ष्मात् तदविज्ञेयं दूरस्थं शान्तिके च तद्। अभिव्यक्तं च भूतेषु विभक्तमिव च स्थिरं भूतभर्ति तत्सद्ज्ञेयग्रसिष्णु प्रविष्णु सः। ज्योतिषामपि तज्ज्योतिः तमसः परमुच्यते। ज्ञानं ज्ञेयं ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य वेष्टितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं शक्तं समासतः मद्भक्तम् एतद्विज्ञाय मध्वायोपपद्यते। प्रकृतिं पुरुषं चैव विद्यानादि उभावपि विकारांश गुणांश्चैव विद्धि प्रकृतिसम्भवान्। कार्यकारणकर्तृत्वे हेतु प्रकृतिरुच्यते। पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान्। कारणं गुणसंज्ञस्य सदसत्यनिजन्मसु। उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः। य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते। ध्यानेनात्मनि पश्यन्ति केचिदात्मनमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये ते जानन्तः श्रुतान्येभ्य उपासते।